नमो नमः। केन्द्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केन्द्रम्। एकस्य संस्कृतभाषा दक्षता पाठ्यक्रमवर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। संस्कृतभाषा दक्षता पाठ्यक्रमस्य वर्गे अद्य वयं बोधनविभक्त्याः पाठं पठिष्यामः। गतवर्गे वयम् एकतः सप्तमी विभक्तिपर्यन्तं पाठान् पठितवन्तः। अद्य सम्बोधनविभक्तिं पठामः। एकः प्रश्नः आगतः अस्ति, तस्य अहं समाधानं कृत्वा अग्रे सरामि। गीता महोदया पृष्टवती अस्ति यत् तत्र तिसृषु इति भवति, तर्हि त्रिषु इति किमर्थं वदामः? तस्य समाधानमस्ति आं महोदय। त्रिशब्दः पुल्लिङ्गे अपि अस्ति, त्रिशब्दः स्त्रीलिङ्गे अपि, त्रिशब्दः नपुंसकलिङ्गे अपि अस्ति। तर्हि पुल्लिङ्गे त्रिशब्दस्य रूपाणि भवन्ति। अहं तस्मिन् दिने अपि कारितवान् अस्मि। त्रयः प्रथमा, त्रीन् द्वितीया, त्रिभिः तृतीया, त्रिभ्यः चतुर्थी, त्रिभ्यः पंचमी, त्रयाणां षष्ठी, त्रिषु सप्तमी। पुल्लिङ्गे तथा नपुंसकलिङ्गे त्रिषु इति सप्तमी भवति। नपुंसकलिङ्गे किं भवति? प्रथमा विभक्ति त्रीणि, द्वितीया विभक्तिः त्रीणि, तृतीया विभक्तिः त्रिभिः, चतुर्थी पंचमी त्रिभ्यः, षष्ठी त्रयाणां, सप्तमी त्रिषु एवं रूपाणि भवन्ति। तर्हि पुल्लिङ्गे तथा नपुंसकलिङ्गे सप्तमी विभक्ति बहुवचनमस्ति त्रिषु। स्त्रीलिङ्गे तिसृ प्रातिपदिकमस्ति शु, शु। नियमः अस्ति, यदि अ अथवा स्वर अस्ति, अ अथवा आ स्वर, तर्हि अत्र स भवति। त्रिषु अत्र अ अथवा आ स्वरः अस्ति वा? न। तर्हि इ अस्ति। कः स्वरः अस्ति अत्र? इ अस्ति। इ। तर्हि मूर्धन्य श भवति। षकार समानः। तिसृषु अत्र स्वरः अस्ति वा कोऽपि? षु एतत् कोऽपि स्वरः अस्ति वा? तिसृषु यहाँ शु से पहले कोई स्वर है क्या? इ न। इ है। इ अस्ति। ई है। इ है। न न न। स से पहले होना चाहिए। हाँ, स से से पहले भी ऊ है। कौन सा ऊ है? तिसृषु। कन्फ्यूजन व्यञ्जनमस्ति। रु। स्वर अस्ति, स्वर ह्रस्व इ। जो शु लिखा है, शु से पहले कोई स्वर है क्या?
नो महोदय। रू कौन सा? रू स्वर। अ, आ, ई, उ, ऋ स्वरः अस्ति न वा? आम् आम् ऋ आम् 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 स्वरः। स्वरः अस्ति। हा, तर्हि तर्हि ऋ इति स्वरः अस्ति। तस्य कारणेन अत्र श मूर्धन्य। मूर्धन्य लिखते। बाकी सब स्वरों को हम याद रखते हैं, बचपन में पढ़े हुए संस्कार के रूप में है, लेकिन ये रू को हम बहुत अनदेखा करते हैं या उसकी उपेक्षा करते हैं। तस्य ऋकारं प्रति अस्माकं ध्यानं न गच्छति। अत्र स्वरः अस्ति रू, तिस् रू रू षु, अतः मूर्धन्य श, अन्यथा सामान्यरूपेण दन्त्य स भवति। अस्तु, तर्हि भवत्याः प्रश्नः आसीत् अत्र तिसृषु वक्तव्यम् अथवा त्रिषु वक्तव्यम्। स्त्रीलिङ्गे तिसृ शब्दः अस्ति, पुल्लिङ्गे तिसृ शब्दः नास्ति, त्रिशब्दः अस्ति, अतः त्रिषु। भवत् समाधानं? गीता महोदय। आम् महोदय। अन्येषां सर्वेषामपि समाधानं जातम्? आम् आम् समीचीनम्। अस्तु, तर्हि अद्य वयम् अग्रे पठामः सम्बोधनविभक्त्याः पाठम्। अजन्त हलन्त शब्दानां सम्बोधनविभक्तिः। अधुना पर्यन्तं वयं द्वितीयं स्तबकं पठामः। प्रथमस्तबके अजन्त हलन्त शब्दानां प्रथमा विभक्तिपर्यन्तम् आसीत्। षट् पाठेषु पृथक् पृथक् सन्ति। तस्मै पाणिनये नमः इति सप्तपि विभक्तीनां मिश्रितः पाठः आसीत्। द्वितीयस्तबके द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी अत्र पर्यन्तं वयं पाठान् पठितवन्तः। तत्र प्रथमम् एवम् एव उपस्थापनवाक्यानि सन्ति। एतानि वाक्यानि उपस्थापनवाक्यानि। एतानि कानि वाक्यानि? उपस्थापनवाक्यानि। उपस्थापनम् इत्युक्ते विषयप्रस्तुति, विषयप्रवेशः, प्रेजेण्टिङ्ग्। विषयस्य अत्र उपस्थापनं भवति, छात्रः विषयम् अवगच्छतु इति। अत्र उपस्थापनवाक्यानन्तरम् अभ्यासवाक्यानि भवन्ति। एतानि अभ्यासवाक्यानि। एतानि कानि वाक्यानि? अत्र वयं प्रैक्टिस् कुर्मः। प्रेजेण्टेशन् अनन्तरम् अस्ति अभ्यासः। अनन्तरम् एतस्य आधारेण एव रूपाणामपि अभ्यासः। अत्र वयं शब्दरूपाणाम् अभ्यासं कुर्मः। अनन्तरं किं कुर्मः वयं? स्वयं वाक्यनिर्माणं, लेखनम्। अभ्यास अनन्तरं भवति प्रयोगः, प्रयोगवाक्यानि। प्रयोगमाध्यमेन वयं पाठं पठामः, कथां पठामः, मध्ये विभक्तीनां प्रयोगं स्वीकृत्य सुभाषितानि अपि पठामः। एवं प्रकारेण वयं सप्तमी विभक्तिपर्यन्तं पठितवन्तः। अद्य सम्बोधनविभक्तिं प्रविशामः। सम्बोधनविभक्तिं। तर्हि अद्य एतानि वाक्यानि कः पठति? उपस्थापनवाक्यानि कोऽपि पठति वा? पठामि। सीताबेन पठति। सीताबेन, स्वागतम्। अजन्त शब्दानां संबोधन प्रयोगाः। अधोलिखितानि वाक्यानि पठत। पुल्लिङ्गे हे मुने पीठे उपविशतु। हे मुनि दक्षिणां स्वीकुरुताम्। हे मुनयः यज्ञशालाम् अलङ्कुर्वन्तु। हे गुरो। सुन्दरम्। एतस्य अर्थम् अवगतवन्तः? हे मुने पीठे उपविशतु, कः अर्थः? हे मुने पाठ के पर बैठो। पीठ, उसके लिए बैठने के लिए आसन होता है, उसको पीठ बोलते हैं। व्यासपीठ अथवा बैठने के लिए जो स्थान है। आजकल हम बैठने के लिए पीठ। अद्यत्वे वयम् उपवेष्टुं किं दद्मः? अतिथिगृहम् पीठं न भवति। किं दद्मः? आसन्दम्।
आसन। कुर्सी। अद्यत्वे आसन्दं दद्मः, पूर्वकाले पीठः, पीठस्य व्यवस्था भवति स्म, लैक् सो अथवा तादृशं सुखासनं। हे मुनि दक्षिणां स्वीकुरुतां। कः अर्थः एतस्य? हे मुनि दक्षिणा स्वीकार करो। किंतु स्पष्ट नहीं हुआ, कुछ तो गड़बड़ हुई। दक्षिणा। हे मुनि आप दोनों ये दक्षिणा स्वीकार कीजिए। हाँ, हे मुने और हे मुनि, अत्र द्वयोः मध्ये कः भेदः अस्ति खलु? आम्। द्वौ मुनौ। द्वौ मुनौ। द्वौ द्वौ मुनि। स्वीकुरुताम् इति द्वौ मुनि। दो मुनि अच्छे से है ना, दो मुनि। दो मुनि है और हाँ, हे द्विवचन, द्विवचनम् इति। हे मुनि, हे दो मुनि अथवा दो मुनिजन, दो मुनिजन। भवतौ, आप दोनों दक्षिणा लीजिए, स्वीकार कीजिए। समीचीनम्। अग्रे, हे मुनयः यज्ञशालां कुर्वन्तु। हे क्या मुनियों। मतलब है इसका? हे मुनियों, हे आप मुनियों सभी यज्ञशाला को सुशोभित कीजिए। कीजिए। तो यज्ञशाला को कैसे अलंकृत करेंगे? वो आसनस्थ होने को है, तो उनके बैठने से ही वो सुशोभित हो जाएगी। अच्छा, ठीक है। और यदि किसी कर्म कर है, दो कर्म है या बहुत सारे कर्मचारी है जो काम करते हैं, उनको कहा हे कर्म कराः यज्ञशालाम अलंकुर्वन्तु, तो क्या अर्थ होगा? तो तोरण वगैरह लगा सकते हैं, सफाई करते हाँ, सकते हैं। देखिए, अलंकुर्वन्तु शब्द एक ही है, क्रियापद है ना, लेकिन यदि हम किसी बड़े व्यक्ति को कहते हैं तो आप इस मंच को सुशोभित कीजिए, यज्ञशाला को अपने से सुशोभित कीजिए। आपका प्रवेश ही यज्ञशाला का अलंकार है। कर्म कर से जो जिनका कार्य है डेकोरेशन वगैरह का या इस तरह का, या बच्चे भी हम आपस में के कार्यक्रमों में शोभा करते हैं, तो उसमें अलंकारों का मतलब कि शोभा बाहरी उपकरणों से बढ़ाई है। तो ये ध्यान रखना, यहाँ कुर्वन्तु ये अलंकार वाक्य है। बड़े व्यक्ति से जब हम कह रहे हैं तो उनको प्रवेश कि आप इसको अलंकार कीजिए, उनको हम नहीं कह रहे आप रंगोली डालिए, तोरण लगाइए, ऐसा। मतलब हाँ, तो ये अर्थ आपको पता चला, लेकिन आपको स्पष्टता होनी चाहिए, दो अर्थ है। हाँ ठीक है, जी। पठतु अग्रे सीतामा। हे गुरु अस्मान् पाठयतु। हे गुरु अत्र आगच्छताम्। हे गुरवः आशीषं यच्छन्तु। समीचीनं, बहुवचन। हे गुरवः, हे गुरवः आशीषं यच्छन्तु, कः अर्थः? हे गुरु जी, हम आप सभी हमें आशीष दीजिए, दीजिए, आशीर्वाद दीजिए। मांग रहे हैं लोग आशीष आशीर्वाद दीजिए। दीजिए। अस्तु, अग्रे। हे विक्रीतः वस्त्रं दर्शय। हे विक्रेतारौ द्रव्याणि दर्शयताम्। हे विक्रेतारः वस्त्राणि दर्शयन्तु। हे विक्रेतारौ द्रव्याणि दर्शयताम्। द्रव्याणि दर्शयताम्। दो दुकानदार द्रव्य बताओ। हाँ, द्रव्य मतलब वस्तु जो मद हम वगैरह कुछ भी हो सकता है कोई। अग्रे, अन्यः कः पठति अग्रे वाक्यानि? अग्रे वाक्यानि कः हाँ, पठति?
अहं वदामि स्वागतं गीता महोदया पठतु अनन्तरं प्राप्तं। हा स्त्रीलिङ्गे हे भगिनी जलम् आनय हे भगिन्यौ आगच्छतं दूरदर्शनं पश्यामः हे भगिन्यः जलं हे भगिन्यः अत्र उपविशत पुनः एकवारं न श्रुतवान् अहं। नेट्वर्क् नास्ति वा प्रायः? जलम् आनय भगिनी को कहता है भगिनी जलम आनय लाओ जल लाओ हे भगिन्यौ आगच्छतं दूरदर्शनं पश्यामः दो भगिनी को कहते हैं भगिन्यौ हे भगिन्यौ आगच्छतं तुम आओ दूरदर्शनम पश्यामः हम सब दूरदर्शनम देखते हैं हे भगिन्यः अत्र उपविशत भगिनी तीन भगिनी है उनको कहते हैं अत्र उपविशत यहाँ बैठो सम्यक् अस्ति वा आं सम्यक् अस्ति। प्राप्तिः पठतु। पठतु। आम् हे स्वागतम्। पुत्री पठ हे पुत्र्यौ आगच्छतम् हे पुत्र्यः हे पुत्र्यौ आगच्छतम् हे पुत्र्यः पश्यत समीचीनम्। अग्रे हलन्तशब्दानां सम्बोधनप्रयोगाः। पठतु। हलन्तशब्दानां सम्बोधनप्रयोगाः हे राजन् सत्यं चर हे राजानौ विवादाय अलम् हे राजानः वृथा सङ्ग्रामं मा कुरुत हे मन्त्रिन् देशस्य का वार्ता हे मन्त्रिणौ विचारं कुरुतम् हे मन्त्रिणः आसनम् अलङ्कुरुत समीचीनम्। अजानौ अलं विवादाय अलम् एतत् सम्यक् अस्ति वा वाक्यम्? विवादाय अलम् इति सम्यक् अस्ति वाक्यं वा? अलं शब्दस्य प्रयोगे का विभक्तिः भवति पठितवन्तः वा? तृतीया विभक्ति महोदय। हाँ, तृतीया भवति। अत्र दोषकारणेन विवादाय इति अस्ति। विवादेन अलम्। हे राजानः वृथा सङ्ग्रामं मा कुरुत सङ्ग्रामेण अलम्। अत्र चतुर्थी अस्ति तत् कुर्वन्तु। विवादाय अलम् इति मास्तु विजयाय अलम् इति संभवति। युवां विजयाय अलम् विजय के लिए पर्याप्त हो विजयी हो सकते हो। रामः रावणाय अलम् ये वाक्य हो सकता है। राम जो है के लिए पर्याप्त है उसको जीतने के लिए। तो अलम शब्द से प्रयोग त्रयम् अस्ति।
आचार्य अत्र विवादाय इस शब्द का अर्थ क्या लेंगे? जिस विवाद से प्रकार अलम, से अलम। विवाद मत कीजिए। अलम जो है विवाद आई, इसको तृतीया कर दीजिए, चतुर्थ होगी। हम्म। हे राजानौ विवादेन अलम, विवाद कुर्वन्तु, तृतीया एव आवश्यकी, चतुर्थी मास्तु। विवादाय अलम नहीं, विवादेन अलम। आप विवाद मत कीजिए, आप आपस में मत लड़िए। हे राजानः वृथा संग्रामम मा कुरुत, इसी को भी यदि हमें कहना होगा कि आप वृथा संग्राम मत कीजिए, किंतु अलम शब्द लगा के कहेंगे तो कैसे कहेंगे? संग्रामेण। अलम अलम वृथा हाँ, संग्रामेण। हाँ, अलम अलम संग्रामेण। अलम संग्रामेण, अलम वृथा संग्रामेण। हाँ, वृथा शब्द लगा दीजिए, अलम वृथा संग्रामेण। तो विवादेन अलम, इसको यदि कहना हो जिससे बहुवचन का वाक्य कहेंगे, विवादेन अलम, इसको करना होगा तो कैसे कहेंगे? विवादैहि अलम। नहीं, विवाद ही नहीं। जैसे हमने पास वाला वाक्य लिया, हे राजानः वृथा संग्रामम मा कुरुतः, इसको हमने अलम शब्द में बदला, बन गया हे राजानः अलम संग्रामेण। अब इसको लोट लकार से हमने शब्द में बदला और उसको अलम से लोट लकार में लाना है, तो कैसे करेंगे? हे राजानौ विवादम हम्म, मा कुरुत। हम्म, मा कुरुतम, मा कुरुतम। मा कुरुतम, युवादम मा कुरुतम। द्वौ स्तः, अतः युवाम विवादम मा कुरुतम, अलम विवादेन अलम मा कुरुतम। आप दोनों भी कीजिए। और एक राजा है तो हे राजन अलम विवादेन, एक है तो भी अलम विवादेन आएगा, तो भी अलम आएगा, और बहुत है तो हे राजन अलम विवादेन। तो यहाँ हे राजन यदि शब्द है तो क्या बन जाएगा? हे राजन, हे राजन अलम विवादेन, तो हे राजन अलम विवाद, और बहुत है तब भी हे राजन अलम विवादेन। तीनों में एक ही बनेगा, किंतु यहाँ पर क्या बनेगा? हे राजन अलम विवादेन, तो क्या बनेगा? हे राजन विवादम मा कु, और दो है तो हे राजन विवादम मा कुरुतम, और बहुत सारे यदि राजा है तो क्या कहेंगे? हे राजन विवादम मा कुरुत। लोट लकार प्रयोग अस्ति तर्हि अत्र परिवर्तनं भवति लकारे। अलम शब्दः व्ययम् अस्ति, अतः विभक्ति वचनं सर्व परिवर्तनं न भवति। तर्हि अलम शब्दस्य प्रयोगे विभक्ति तृतीया अस्ति, किन्तु प्रयोगः, और अलम शब्द यदि चतुर्थी विभक्ति तर्हि रामः युद्धं करोति, विजयः कस्य भविष्यति? रामस्य। तर्हि रामः
रावणाय अलम्। किमपि कार्यं करणीयमस्ति, भीमः भीमः दुर्योधनः भीमः दुर्योधनाय अलम्। अस्तु, अत्र तु वयं जानीमः भीमस्य कृष्णः कंसाय अलम्। किमपि कार्यं करणीयमस्ति, कार्य मैं कर सकता हूँ, जैसे कि मैं पढ़ा सकता हूँ, मैं पढ़ा सकता हूँ। पाठनाय अलम। भारतीय सेना विजय कर सकती है, क्या करेंगे? આ બધું ભરતા નહીં હો અમે. એમને એમ જ મૂકી દઈએ. भारतीय सेना विजयं शक्नोति, तर्हि किं वदामः? भारतीय सैन्यम् अथवा सेना शब्दद्वयमपि सम्यक् अस्ति। भारतीय सैन्यं विजयाय अलम। अलम, अथवा जिसको जीत सकते विजयाय अलम, अथवा पाकिस्तान को जीत सकते हैं तो पाकिस्तानाय अलम, श्रीलंका को जीत सकते श्रीलंकायै अलम, और विश्व विजय कर सकते तो विश्व विजयाय अलम। सेवा कर सकता है भारतीय सेना, सेवा, भारतीय सेना सेवायै अलम। विविध विपदाएं आती है, उन विपदाओं से निपटने के लिए शब्द है, और बहुवचनम् अस्ति। भारतीय सेना विपदः विपदः चतुर्थी विभक्ति किं भविष्यति रूपम्? भारतीय सैन्यं विपद विपद्भ्यः अलम्। अस्तु, अलम शब्द से प्रयोग अस्ति, चतुर्थी भवति, किन्तु अत्र अस्ति तृतीया विभक्ति अलम्। हे मंत्री देशस्य का वार्ता? हे मंत्रिणो विचारं कुरुतम्। हे मंत्रिणः आसनम् अलङ्कुरुत। अस्तु, अजन्त हलन्त शब्दानां संबोधन प्रयोगाः। एतानि वाक्यानि अक्षय महोदय पठति वा? सुषमा महोदय अस्ति वा? आम् आचार्य। आम् आचार्य। हाँ, सुषमा महोदय पठतु, पुनः भवत्याः गमनं भवति कदाचित्। आम् आम्। अजन्त हलन्त शब्दानां संबोधनप्रयोगाः। पुल्लिङ्गे गुरोः मां पाठयतु। गुरु एकवारम् भोजनम् आम्। एकवचने पुनः एकवारम्। गुरो मां पाठयतु। गुरु भोजनं कुरुतम्। गुरवः मां पाठयत। हरे अत्र आगच्छ। हरि अत्र आगच्छताम्। हरयः अत्र उपविशत। शिशो रोदनं मा कुरु। शिशु रोदनं मा कुरुतम्। शिशवः दुग्धं पिबत। भ्रातः एषां मम लेखनी। भ्रातरौ युवां कुत्र गच्छतः? भ्रातरः वयं मिलित्वा गीतं गायाम। सुंदरम, बहुत उत्तमम्। आचार्य जी, मैं लेफ्ट हो जाऊं? हाँ, अभी मीटिंग शुरू शक्नोति। हो गई। जी आमां। जी, धन्यवाद। सभी को नमन। स्वागतम, नमो नमः। आवली महोदय, भवती पठति वा अग्रे हलन्त शब्दानां संबोधनवाक्यानि? आम्। स्वागतम्।
सुहृतः मम गृहम् आगच्छतु सुहृदौ पुनः एकवारं प्रथमा विभक्ति एक वचनम हा, सुहृत सुहृत् सुहृत् हम्म। मम गृहम् आगच्छतु समीचीनं। सुहृत् फिर से बोलूं न सम्यक् अस्ति। हृत् सुहृतः नहीं सुहृत् मम गृहम् आगच्छतु। सुहृत् सम्यक् अस्ति। सुहृत् मम गृहम् आगच्छतु सुहृदौ मम गृहम् आगच्छताम् सुहृदः सेवाकार्यं कुर्वन्तु न्यायवादिनः न्याययुक्तं वदतु न्यायवादिनौ कलहं न कुरुताम् न्यायवादिनः सत्यम् आश्रयन्तु विद्वन् भवान् कति ग्रन्थान् रचितवान् विद्वांसौ कुतः आगतवन्तौ विद्वांसः भवन्तः किम् इच्छन्ति स्त्रीलिंगे समीचीनं। आगे पर्याप्तं। सुहृत् मम गृहम् आगच्छतु सुहृदौ मम आगच्छताम् सुहृदः सेवाकार्यं कुर्वन्तु। सुहृत् शब्द अस्ति प्रथमा विभक्ति अपि सुहृत् सुहृदौ सुहृदः बोधन प्रथमा अपि समाना एव अस्ति। हलन्त शब्देषु प्रायः कृत्वा अत्र परिवर्तनं न भवति। हलन्त शब्देषु प्रायः विभक्तीनां परिवर्तनं न भवति। हे न्यायवादिन् न्यायवादी इति अस्ति तर्हि परिवर्तनम् अस्ति। न्यायवादिन् राजा राजानौ राजानः हे राजन् आत्मा आत्मानौ आत्मानः अत्र परिवर्तनम् अस्ति। विद्वान् विद्वांसौ विद्वांसः अत्र परिवर्तनम् अस्ति। तर्हि कुत्र परिवर्तनं भवति कुत्र न भवति इति अवधानं कुर्वन्तु। विद्वान् विद्वांसौ विद्वांसः किन्तु संबोधने हे विद्वन् सुहृत् सुहृदौ सुहृदः मरुत् मरुतौ सरित् सरितौ सरितः तकारान्त दकारान्त अस्ति तत्र परिवर्तनं नास्ति। भगवान् भगवन्तौ भगवन्तः धन धनवन्तौ धनवन्तः अत्र ह्रस्व भवति। भगवान् भगवन् धनवान् धनवन् न्यायवादिन् इति प्रातिपदिकमस्ति तत् न्यायवादिन् योगिन् गुणिन् नकारान् सन्ति तत्र यत् प्रातिपदिकम् अस्ति तस्य एव प्रयोगः भवति। विद् अस्ति सकारान्तः किन्तु प्रयोगः अत्र भवति संबोधने विद्वन् विद्वन् हे विद्वस् न हे विद्वन्। मनः सकारान्त शब्द अस्ति यः तपः हे मनः। कर्मन् कर्मन् कर्मणि कर्म कर्मणि कर्मणि हे कर्मन् हे कर्मणि हे कर्माणि। तर्हि कुत्र कथं परिवर्तनं भवति संबोधने इति वयम् अवगच्छामः। अस्तु स्त्रीलिङ्गे अक्षय महोदय पठतु। आं महोदय। भगिनी सीवनं जानासि किं भगिन्यौ वाटिकां किमर्थं गतवत्यौ भगिन्यः आगच्छत मातः अद्य पायसं पच मातरौ अस्माभिः सह तिष्ठतम् मातरः अस्मभ्यं भोजनं दत्त स्वसः मम साहाय्यं कुरु स्वसारौ युवां पुष्पाणि अवचिनुताम् स्वसारः समयपालनं कुरुत। महोदय भवतः ध्वनिः गच्छति मध्ये मध्ये। हे भगवान् अधुना आगच्छति वा? आम् अधुना आगच्छति। डबल जॉइन करोमि तदा गच्छति प्रायः।
ऋकारान्त शब्द अस्ति पुल्लिङ्गवते पितः तु पितरः मातः मातरौ मातरः स्वसारौ स्वसारः एवमेव। अत्र सम्बोधनरूपेण अभ्यासं कुर्मः। कविः तस्य सम्बोधनरूपाणि अहम् इतः वदामि, मया सह भवन्तः स्थाने एव वदन्तु। कविः हे कवे, हे कवि, हे कवयः इकारान्त शब्द। उकारान्तः गुरुः भानुः विष्णुः शिशुः इति पश्यामः। द्वित्रान् इतोपि इकारान्त शब्दान् स्वीकुर्मः। मुनि हे मुने, हे मुनि, हे मुन। हरे हरि शब्द हे हरे, हे हरि, हे हरयः। कपिः ऋषिः मुनिः एवं इकारान्त शब्दाः सन्ति, तेषां प्रयोगः एवं भवति। एकं वाक्यं बहुधा प्रार्थनायां हरेव, हरे अव। हरि शब्द से संबोधन अस्ति हरे, हरे और अव, अवतु ताम अवन्तु, रक्षतु रक्षताम रक्षन्तु, अवतु रक्षतु और अव अर्थात रक्ष, हे रे रक्ष। गुरु शब्द अस्ति पुल्लिंग। अहं वदामि, मया सह एव भवन्तः तत्र स्वस्थाने वद। हे गुरो, हे गुरु, गुरवः। हे इति शब्द अनिवार्यः नास्ति, लगाना आप जरूरी है। चाहे तो लगा सकते हैं, चाहे तो नहीं लगा सकते। पर प्रथमा संबोधन में पता कैसे लगेगा? भेदस्य बोधः कथं भवति? हे स्थापयामः तदा, अथवा वाक्ये प्रयोगः भवति तदा। गुरु पाठयताम्, तेन बोधः भवति। अत्र संबोधन गुरु इति लिखितमस्ति, तर्हि प्रथमा अथवा संबोधन इति भेदस्य बोधः न भवति। तर्हि हे भोः इति शब्दानां प्रयोगः भवति। भानुः संबोधनम्। हे भानो, हे भानु, हे भानवः। शम्भुः विष्णुः, शिशुः एवं एव भवति। विष्णु शब्दं स्वीकुर्मः। हे विष्णो, हे विष्णु, हे विष्णवः। दाता पिता भ्राता माता स्वसा स्त्रीलिंग ऋकारः। तर्हि एकं शब्दं पुल्लिंगं स्वीकुर्मः दाता, एकं शब्दं स्त्री माता। हे दातः, हे दातारौ, हे दातारः। संबोधन प्रथमा। मा हे मातः, हे मातरौ, हे मातरः। पिता माता भ्राता एतेषां रूपाणि पिता पितरौ पितरः, भ्राता जामाता। स्वसा इति सः, हे स्वसारौ, हे स्वसार इति भेदमपि स्मरणे स्थापयामः। हृत् तकारान्त अस्ति। हे सुहृत्, हे सुहृदौ, हे सः। मरुत् शब्द सरित् शब्दः एतेषाम् एवम् एव प्रयोगः भवति। नकारान्त शब्द अस्ति राजन् तथा मन्त्रिन्। हे राजन् एवमेव आत्मन् शब्द अस्ति। हे आत्मन्, हे आत्मानौ, हे आत्मानः। मन्त्रिन् योगिन् धनिन् एतेषाम् एवमेव रूपाणि। हे धनिन्, हे नौ, हे धनिनः। श्रीमान् अत्र प्रातिपदिकम् अस्ति। श्रीमन्। हे श्रीमन्। प्रातिपदिकं किमस्ति? प्रातिपदिकं सम्बोधनं न, प्रातिपदिकं। क्षम्यतां, श्रीमन्। श्रीमन्। श्रीमत् किं प्रातिपदिकमस्ति? श्रीमत्, बलवत् धनवत्। श्रीमत् शब्द स्त्रीलिंगे श्रीमती। भवत् शब्दस्य प्रातिपदिकं भवत्, भवान्। भवत् शब्द सर्वनाम अस्ति, अतः तस्य संबोधनं न भवति। हे श्री, हे श्रीमन्तौ, हे श्रीमन्तः। श्रीमान् श्रीमान्तौ, श्रीमान् श्रीमन्तौ, श्रीमन्तः।
भगवत्, गुणवत्, बलवत्, बुद्धिमत्, शक्ति एतेषां प्रयोगः एवमेव भवति। हे बुद्धिम, हे बुद्धिमन्तौ, हे बुद्धिमन्तः। न्यायवादिन् प्रातिपदिकमस्ति न्यायवादिन्, विभक्ति न्यायवादी। हे न्यायवादिन्, हे न्यायवादिनौ, हे न्यायवादिनः। विज्ञानी एवमेव विद्वस् प्रातिपदिकमस्ति, कथं भविष्यति? हे विद्वत्, हे विद्वांसौ, हे विद्वांसः। तर्हि संबोधने तथा प्रथमा विभक्त्याम् एकम् अवधानयोग्यम् अथवा सूचना अधः पश्यन्तु। एतानि संबोधनरूपाणि, संबोधने द्विवचन बहुवचनयोः रूपाणि पृथक् भवन्ति। एकवचनस्य रूपं तु प्रायः भिन्नं भवति। एकवचनस्य रूपं प्रायः भिन्नं भवति। वचन बहुवचन प्रथमा विभक्ति तथा संबोधन प्रथमा एतयोः भेदः न भवति। अभ्यासः अस्ति रूपाणां लेखनस्य। शक्नुवन्ति न? इकारान्त, उकारान्त, उकारान्त, नकारान्त। अधुना अभ्यासाः सन्ति। अत्र मिश्रिताः अभ्यासाः। इकारान्त एकवचनमपि अस्ति, द्विवचन बहुवचनमपि अस्ति। यथा 12 वाक्यमस्ति। शिशवः संबोधने किं भविष्यति? शिशवः, शिशवः वचने अस्ति, बहुवचने। बहुवचने। तर्हि कथं रूपं भविष्यति बहुवचने? हे शिशवः, हे शिशवः। राजः, दातारः, राजानः, राजान, दातारः नहीं, राजा। हे राजानः, मम हे राजानः। राजानः कस्मिन् वचने अस्ति? बहुवचने। तर्हि हे राजानः, हे राजा। अस्तु, भारतमाता संबोधने कथं भविष्यति? किं रूपं संबोधने? हे भारत मातः, हे भारत मातः। माते इति नास्ति संबोधनं संस्कृते, स्मरन्तु। कुत्रचित् वयं धारावाक्येषु पश्यामः, मालिकासु तत्र हे माते इति। तत्र भाषागतं स्यात्, किन्तु संस्कृते माते इति न। मातः किं संबोधनमस्ति? मातः। भ्रातरौ, हे भ्रातरौ, योगिनौ, हे योगिनौ, शक्तिमन्तौ, हे हे शक्तिमन्तौ। शक्तिमन्तौ। समीचीनम्। अभ्यासः 2+100। अत्र रविः, माता, भ्राता एतेषां बोधनरूपाणि लिखन्तु। किमर्थं यः विद्यालयं न आगतवान् भवान्? रविः इति विकल्पः। तर्हि वाक्यपूर्तिः। हे रवे, किमर्थं यः विद्यालयं न आगतवान् भवान्? समीचीनम्। हे रवे, किमर्थं यः विद्यालयं न आगतवान् भवान्? अद्य भोजने किमस्ति? हे माता, हे मातः, अद्य भोजने किम् अस्ति? किम् अस्ति? समीचीनम्। भवती भानुवासरे गृहम् आगच्छतु। सरस्वती। हे सरस्वती, भवती भानुवासरे मम गृहम् आगच्छतु। तर्हि दीर्घ ईकारान्त शब्द अस्ति। नदी, लेखनी, सरस्वती, पार्वती,
तर्हि ह्रस्व इकारः भवति भगिनी भगिनी जननी जननी हे जननी हे जननी यदि अकारान्त शब्द लिङ्गः हे रामः हे बालकः तर्हि किं भवति अ हे देवः हे देवः वः शब्दः अस्ति तर्हि हे देवः भवति आम् हे देवः विसर्गः भवति वा न हे देव हे देव हे आचार्यः सत्यं वा हे आचार्यः सत्यं वा हे आचार्य हे आचार्य हे आचार्य तर्हि किं भवति अः स्थाने अ हे आचार्य इकारान्त शब्द अस्ति लिङ्गं स्वीकुर्मः क्रमशः हरिः ऋषिः मुनिः हे हि सत्यं वा हे हरिः वा हे हरि हे हरे हे हरे हे मुनि हे हरे हे मुनिः सत्यं वा हे मुने मुने हे मुनि हे ऋषिः हे ऋषि हे ऋषि तर्हि इकारान्त स्थाने परिवर्तनं किमस्ति ए अस्तु ए अस्ति उकार स्वीकुरु गुरुः भानुः शिशुः हे गुरुः तर्हि सत्यं रूपं वा हे गुरु हे गुरु हे गुरु हे हे गुरो हे भानुः हे गुरु हे हे- भानो हे हे भानु शिशुः हे शिशो हे शिशो हे शिशु अस्तु गौः इति शब्दः अस्ति तत्र गौः इति भवति ऋकारान्तं पश्यामः ऋकारान्त स्थाने परिवर्तनमस्ति अह ऋकारान्त स्थाने परिवर्तनं किमस्ति अह मात् अथवा पितृ शब्दः अस्ति तद् ऋकारान्त अस्ति ऋ स्थाने किं भवति अह मात् ऋ तृ न मात् अह मातः तर्हि ऋकारान्त शब्दस्थाने पितृ हे पितः तो हे पिता बोधने न न हे पितः भ्राता हे भ्रातः भ्राता हे भ्रातः हे भ्रातः एतत् वयं दृष्टवन्तः पुल्लिङ्गशब्दः अधुना स्त्रीलिङ्गे शब्दः यदि आकारान्त आ अन्ते अस्ति आकारं रमा माला बालिका शिक्षिका आचार्य किमस्ति सम्बोधने हे रमा ए हे रमे हे रमे हे हे लता हे बाले हे लते हे हे बालिका लते हे शिक्षिका हे शिक्षिके अस्तु ह्रस्व इकारान्त अस्ति श्रुति कस्यचित् नाम अस्ति श्रुति मराठी मध्ये बहुधा अहं दृष्टवान् अस्मि भिन्नं लिखन्ति श्रुति इत्युक्ते एवं लिखन्ति अतः मराठी अनुसारं न वदामि अत्र वयं संस्कृतम् एव अनुसरामः श्रुति एषः श अस्ति शु और नीचे र लगाया था श्रु ति ह्रस्व इकारान्त शब्द अस्ति श्रुति स्मृति मति तत्र अवधानं किं स्थापनीयं वयं संस्कृतं पठामः
अतः संस्कृतलेखन वयमत्र स्वीकुर्मः। मराठीभाषायाम् एतत् उच्चारणं स्यात् सम्यक् अस्ति वा तत् मराठीभाषायाः विषयः। गुजरातीभाषायां लिखन्ति, यदा गुजरातीं पठामः तदा पश्यामः, अन्यभाषां पठामः तदा तस्याः लेखनशैली व्याकरणम् आवश्यकम्। अत्र संस्कृतं पठामः तर्हि भाषायाः अत्र वयं संस्कारान् न स्थापयामः। श्रुति स्मृति ह्रस्व इकारं शब्दस्ति, विशेषण इकारलेखने अधिकः सम्भवति। श्रुति ह्रस्व इकारन्तस्य श्रुति शब्द, तर्हि भविष्यति ई स्थाने ए, यथा पुल्लिङ्गे अस्ति। श्रुति हे श्रुते हे श्रुते, प्राप्ति हे प्राप्ते हे प्राप्ते हे प्राप्ते, आकृति हे आकृते हे आकृते हे। हाँ, यदि शब्दः दीर्घ इकारान्त अस्ति तर्हि ए न भवति, तस्य स्थाने किं भवति? ह्रस्व इ। दीपावली हे दीपावली, तर्हि सम्बोधनं किं भविष्यति? हे दीपावली हे अश्विनी, सम्बोधनं हे अश्विनी ह्रस्व इ। हे सरस्वती हे सरस्वती। तर्हि संभावना अस्ति यत् दोषः सम्भवति, अतः एतस्य अवधानं कुर्वन्तु। ह्रस्व इ अस्ति तर्हि ए भवति, दीर्घ इ अस्ति तर्हि तस्य स्थाने ह्रस्व इ। अस्तु, उकारान्त मध्ये अपि द्विविधाः शब्दाः सन्ति अत्र, ह्रस्व उ तथा दीर्घ। ह्रस्व उ अस्ति तर्हि तस्य स्थाने किं भवति? ओ, लिङ्गे अस्ति। धेनु हे धेनुः, हे धेनु हे धेनोः, हे धेनु। चंचु रज्जु रेणु, हे रेणु। हे रेणु हे रेणु रेणु। वधू शब्द अस्ति, हे वधू। हे वधू। अग्रे अस्ति ऋकारान्त शब्दः, अग्रे ऋकारान्त शब्द अस्ति मातृ स्वसः। अत्रापि पश्यामः, यथा पुल्लिङ्गे अस्ति तथैव अत्र अह इति भवति। हे माता हे मातः। हे हे मातः। हे स्वसा हे स्वसः। हे सः। एवं अजंत शब्दानां स्त्रीलिंग सवितः होगा। हाँ, शब्द स्त्रीलिंगस्य नास्ति, अतः हे सवितः होगा। और किसी का तो आपको सविते कह के बुलाना चाहिए, यहाँ पर यही है। ठीक है, अब ये तो हो गया जो सामान्य नियम है। एक दो आपको ध्यान रखना पड़ेगा, वो मैं आपको यहाँ बता देता हूँ। माता एतस्य कृते एकं शब्दम् अहं पाठितवान् अस्मि, स्मरन्ति वा? कृते कः कः शब्दः अस्ति पर्यायवाची? जननी। जननी। इतोपि कः शब्दः अस्ति? अम्बा। अम्बा। हाँ, तर्हि अम्बा शब्द, अम्बा शब्दस्य संबोधनं किं भवति? अम्ब। हे अम्ब। क्या बनेगा? अम्बः अथवा अम्बे, क्या बनेगा? अम्ब। विशेष नियमः अम्ब। हाँ, विशेषतः नियमः अस्ति। भवन्तः शिवाजी महोदय एकं वाक्यं स्मरन्ति वा? शिवाजी महोदयस्य धारावाहिकेषु अपि बहुधा दर्शयति। वयं टी शर्ट इत्यादिकं निर्मामः, तत्रापि लिखितं भवति जगदम्ब। हाँ,
जगदम्ब अत्र प्रातिपदिकं किमस्ति? जगदम्बा। जगद अम्बा, जगदम्बा। तस्य संबोधनं किं भवति? जगदम्ब। हे जगदम्बा। जगत मातः। शिवाजी जिनकी करते थे देवी को, उसको जगत माता के रूप में मान्यता प्राप्त है, मातः जगदम्ब। तो इसीलिए जो भी वो कार्य करते थे वहां पर उनको जगदम्ब अहम विजयी भवेयम, अहम सफल यशस्वी भवेयम, हे जगदम्ब। तो हमेशा उनका स्मरण करते थे, संबोधित करते थे। तो इसीलिए उस वाक्य को हमने अपना लिया, जगदम्ब। किंतु क्यों जगदम्ब लिख, कारण शायद ही किसी को पता हो, क्योंकि भाषा को हम नहीं पढ़ते। हे जगदम्ब, जगदम्बा, जगदम्ब, जगदम्बे अस्ति, अम्बा अम्ब, जगदम्बा जगदम्ब। तो विशिष्टः नियमः अस्ति स्मरन्तु। और ध्वनिः मित्रं गच्छति। शब्द ध्वनिः सम्यक् जो नास्ति महोदय। सम्यक् नास्ति, कम्पनं भवति, मध्ये मध्ये एकः शब्दः गच्छति। किम् अधुना सम्यक् अस्ति वा? आम्, मध्ये मध्ये अस्ति कम्पनं। कारणं न जानामि किमर्थम् एवं भवति। अस्तु, किञ्चित् मैक् दूरे स्थापयतु आचार्य। मैक् बहु दूरे स्थापयामि तदापि एवं भवति, समीपे स्थापयामि तदापि एवं भवति। कॉलर मैक् स्थापयामि तर्हि अहं श्रोतुं न शक्नोमि, सा समस्या। अस्तु, तो जगदम्ब, अम्ब, अम्बा शब्दस्य कृते विशिष्टः नियमः। अधुना सम्यक् अस्ति? आं महोदय। अस्ति। अम्बा जगत्, एतस्य शब्दस्य कृते विशिष्टः नियमः। तो अम्ब, अम्बे इति नास्ति, परीक्षायां शक्नोमि। अम्बा एतस्य सम्बोधनं लिखन्तु। किं लिखिष्यन्ति? अम्बा, अम्बे, अम्बाः, अम्ब इति विकल्पाः सन्ति। कस्य विकल्पस्य चयनं कुर्वन्ति? अम्ब। हे हे अम्ब, अम्बे इति चेदपि न स्पष्टव्यम्। अस्तु, मित्रं शब्दः अस्ति, तस्य सम्बोधनं भवति मित्र। हे मित्र। अस्तु, हलन्तशब्दानां सम्बोधनरूपाणि दृष्टवन्तः। तर्हि एतत् कृत्वा अत्र वयम् अभ्यासं लिखामः। 101, 102, 103। अत्र सम्बोधनरूपाणाम् अभ्यास। अग्रे सम्बोधनरूपाणि सन्ति, इकारान्त, उकारान्त, ऋकारान्त। पृष्ठ 262। ध्वनिः स्पष्टः अस्ति अधुना? कम्पनं भवति मध्ये मध्ये। एकक्षणं मैक् परिवर्तयामि, अन्यत् कार्यं करोति चेत् पश्यामि। अस्तु, अधुना चालयामि एवमेव, यदि भवति तर्हि। अधुना सम्यक् अस्ति वा, इतोपि कम्पते? न न, सम्यक् अस्ति। न, सम्यक् अस्ति। अस्तु, अभ्यासः अस्ति 101, 102, 103। अत्र सम्बोधनानि लेखनीयानि सन्ति। 103 मध्ये उपरिष्टात् पृथक् सम्बोधनरूपाणि लिखन्तु। गिरि, गिरे, मूर्ति, मूर्ति, चित्रभानुः, चित्रभानो, शुभानु इति सम्बोधनमस्ति। तर्हि किम् एकवचने, द्विवचने, बहुवचने इति सर्वं लेखनीयमस्ति।
अग्रे अभ्यास अस्ति सम्बोधनरूपाणि। इकारान्त उकारान्त ऋकारान्त यदहं लिखितवान् तदनुसारम् अत्र रूपाणाम् अभ्यासः अस्ति। हलन्त शब्देषु नकारम्। एतेषु विशेषम् अवधानम् आवश्यकम्। राजा आत्मा गुणी विज्ञानी इति रूपाणि सन्ति। अत्र रवे इति शब्दः अस्ति, रूपम् अस्ति, पदम् अस्ति। प्रातिपदिकं किं? मातः भ्रातः अत्र प्रातिपदिकं किं? प्रातिपदिकपरिचयः अस्ति। कर्तुं शक्नुवन्ति खलु? आं महोदय। अग्रे संबोधन प्रथमायाः कः अस्ति? भवत्सु कः पठति? अहं अहं पठामि वा? पठामि। पुष्पमहोदय पठतु। एकं पृष्ठं पुष्पमहोदय, द्वितीयं पृष्ठं संबोधन प्रथमा। प्रश्नमञ्चः। गुरुः भोः छात्रा अद्य प्रश्नमञ्चकार्यक्रम अद्य प्रश्नमञ्चकार्यक्रमम् आयोजयामः। छात्राः एवम् अस्तु गुरु, उत्तमः अयं प्रस्तावः। वयं सर्वे सज्जाः स्मः। गुरुः अस्तु तर्हि अहं यं छात्रम् उद्दिश्य प्रश्नं पृच्छामि, स एव उत्तरं ददातु। छात्राः अस्तु आचार्य, यथा आदिशति भवान् तथा वयम् आचरामः। रविः गुरुपत्नीम् अभिलक्ष्य, मातः भवती अपि अस्माभिः सह प्रश्नमञ्चकार्यक्रमे भागं गृह्णातु। गुरुमाता अस्तु पुत्र, अहमपि पश्यामि प्रश्नमञ्चकार्यक्रमः कीदृशः भवति इति। गुरुः यशस्वी त्वं वद, गणेशोत्सवः कदा भवति? यशस्वी गुरुदेव, गणेशोत्सवः भाद्रपद शुक्लचतुर्थ्यां भवति। गुरुः उत्तरं समीचीनं। गौरी त्वं वद कालिदास विरचितस्य प्रसिद्धस्य नाटकस्य नाम किं? गौरी श्रीमद् अभिज्ञान शाकुन्तलम्। गुरुः अस्तु उत्तमम्। श्रीपते त्वं वद, वेदाः कति सन्ति? श्रीपतिः महोदय, वेदाः 4 सन्ति। गुरुः साधु श्रीपते, साधु सत्यम् उत्तरितं। शम्भो त्वं वद श्रुतिः इति शब्दस्य कः अर्थः? शम्भुः पर्याप्तं। शम्भुः बहु सुन्दरम्। अग्रे प्राप्तिः पठतु। अग्रे आम्। शम्भुः किञ्चित् विचिन्त्य स्वगतम्, हे भगवन्, कठिनः प्रश्नः एषः। आचार्य अहं न जानामि। गुरुः तेजस्विन्, त्वं जानासि किम्? तेजस्वी नहि गुरो, अहमपि न जानामि। गुरुः कावेरी, किं त्वम् उत्तरं वदसि? कावेरी आचार्य अहमपि न जानामि। गुरुमातरम् उद्दिश्य, मातः भवती एव अस्माकं साहाय्यं करोतु। गुरुमाता अस्तु तर्हि अहमेव वदामि। श्रुतिः इति शब्दस्य अर्थः वेदः इति भवति। गुरुः सुहृत् त्वं वद, वेदेषु कः वेदः लोकवेद इति नाम्ना प्रसिद्धः अस्ति? सुहृत् न जानामि आचार्य। गुरुः
साधो तर्हि त्वं वद। साधुः अर्थ अथर्ववेदस्य लोकवेद इति नाम प्रसिद्धम्। गुरुः उत्तरं समीचीनम् अस्ति। सर्वान् अभिलक्ष्य। साधु विद्यार्थिनः। साधु परम् इदानीं सायंकालः सञ्जातः अस्ति। अतः प्रश्नमञ्च कार्यक्रमम् अत्रैव समापयामः। सन्ध्यावन्दनानि कर्मसु च व्यापृताः भवेम। भारतीयपरम्परायाः रक्षणम् अस्माकं परमं कर्तव्यं खलु। छात्राः यथा आदिशति गुरुः। बहु उत्तमम्। प्रश्नमञ्चः इति कार्यक्रमः अस्ति। प्रश्नमञ्चे विविधप्रश्नानाम् आयोजनं भवति। विविधान् प्रश्नान् पृच्छामः, तत्र तस्य विषये सामान्यज्ञानपरीक्षणं वयं वक्तुं शक्नुमः। अत्र प्रश्नमञ्जुषा, प्रश्नमञ्चः, सामान्यज्ञानपरीक्षणम् इत्यादि एतस्य नामानि सन्ति। तेन अस्माकं ज्ञानस्य परीक्षणं भवति। वयं किं जानीमः, किं न जानीमः, किं स्मरामः, किं न स्मरामः, कुत्र वयं व्यवहारकाले अवधानं कुर्मः, कुत्र अवधानं न कुर्मः इत्यादि। अत्र केचन प्रश्नाः विषयगताः भवन्ति, केचन सामान्यरूपेण भवन्ति, विषयेषु न भवन्ति, किन्तु वयं अस्माकं ध्याने ते प्रश्नाः, तेषाम् उत्तराणि वा भवन्तु इति अपेक्षितम्। अतः अत्र एकस्य प्रश्नमञ्च कार्यक्रमस्य आयोजनं कुर्मः। गुरुः भो छात्राः आगच्छत, वयम् अद्य प्रश्नकार्यक्रमम् आयोजयामः। छात्राः इति सम्बोधनस्य रूपम् अस्ति। अग्रे छात्राः वदन्ति, एवमस्तु गुरो, अयं प्रस्तावः, वयं सर्वे सिद्धाः स्मः, सज्जिताः स्मः। अत्र सम्बोधनपदं किमस्ति? गुरो। यदि प्रथमवाक्यस्य वयं एकवचने परिवर्तनं कुर्मः तर्हि रूपं भविष्यति। पूर्णं वाक्यं कथं भवितुं शक्नोति? गुरुः वदति, भो छात्राः आगच्छत, एतत् वाक्यमस्ति पूर्णम्। एतस्य यदि एकवचने वयं परिवर्तनं कुर्मः, भोः छात्र आगच्छ, अद्य प्रश्नमञ्च कार्यक्रमम् आयोजयामः। समीचीनम्, उत्तमः प्रयत्नः अस्ति। किञ्चित् अवधानम् आवश्यकम्। एवं प्रतीयते वा? भो छात्रः आगच्छतु। न, आगच्छत इति अस्ति, तस्य आगच्छत एतस्य एवं भवति वा? अहं तदपि कर्तुं शक्नोमि, एकवचने बहुवचने। आगच्छामः, आयोजयामः इत्युक्ते अत्र गुरुः अपि सम्मिलितः अस्ति। अत्र गुरुः अपि अत्र सम्मिलितः अस्ति। वयम् आयोजयामः, किन्तु एकवचने यदि कुर्मः तर्हि गुरुः एकः छात्रः। तर्हि किं वचनं भवति? कति जनाः अभवन्? गुरुः तथा छात्रः। क्षम्यताम्, अद्य प्रश्नमञ्च कार्यक्रमम् आयोजयावः, द्विवचनं। गुरुः अपि अत्र सम्मिलितः अस्ति। अतः भो छात्र आगच्छ, अद्य प्रश्नमञ्च कार्यक्रमम् आयोजया। गुरुः सम्मिलितः नास्ति तर्हि भवान् आयोजयतु, त्वम् आयोजय इति भवति। अग्रे एवमस्तु गुरु, अयम् उत्तमः प्रस्तावः अस्ति। एतदर्थं सिद्धाः स्मः, सज्जिताः स्मः। गुरुः वदति, अस्तु तर्हि यं छात्रम् उद्दिश्य अहं प्रश्नान् पृच्छामि स एव उत्तरं ददातु। प्रश्नमञ्चे किं भविष्यति? यं छात्रम् उद्दिश्य, यस्य छात्रस्य नाम स्वीकृत्य
अहं प्रश्नं पृच्छामि, अन्यः उत्तरं न वदतु, सः एव उत्तरं वदतु। अस्तु आचार्य, यथा आदिशति भवान् तथा वयं करामः। रविः गुरुपत्नीः, गुरुपत्नी अभिलक्ष्य, अभिलक्ष्य इत्युक्ते ये सामने अभिलक्ष्य इत्युक्ते उद्दिश्य हाँ, उद्दिश्य, अत्र पर्याय शब्द अस्ति उद्दिश्य, अभिलक्ष्य, उनको अभिलक्षित करके, उनको संबोधित करके। भवती अपि अस्माभिः सह प्रश्नमञ्च कार्यक्रमे भागं गृह्णातु। अस्तु पुत्र। माता वदति, गुरुमाता संबोधनं किं भविष्यति? हे गुरुमात, हे गुरुमातः, हे गुरुमातः। अग्रे यशस्वी इति नाम्नः छात्रः अस्ति। यशस्वी, यशस्विनौ, यशस्विनः, कस्यचित् नाम अपि सम्भवति। तर्हि हे यशस्विन्, त्वं वद, गणेशोत्सवः कदा भवति? वयं सर्वे गणेशोत्सवम् आयोजयामः। अधुना शीघ्रमेव आगामि सप्ताहे गणेशोत्सवः आगच्छति, एतस्मिन्नेव सप्ताहे। तर्हि वयं गणेशोत्सवं कदा आचरामः, कदा आयोजयामः? एतत् पाठनस्य विषयः एषः नास्ति, नास्ति, अस्माकं सामान्यज्ञानस्य अस्ति। ध्याने भवतु। तर्हि यशस्वी गुरुदेव, अब गुरुदेवः शब्द संबोधनं गुरुदेव, गुरुः शब्द अस्ति, तर्हि संबोधनं गुरो। हे गुरुदेव, गणेशोत्सवः भाद्रपद शुक्ल चतुर्थ्यां भवति। भाद्रपद मासस्य शुक्लपक्षस्य ख्यां तिथ्यां, तिथौ वा भवति। उत्तरं समीची। गौरी, गौरी संबोधनं गौरी। वयं दृष्टवन्तः दीर्घ इ, तत्र परिवर्तनं किं भवति? ह्रस्व इ। गौरी, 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 त्वं वद। कालिदास विरचितः, विरचितस्य कालिदासरचितं प्रसिद्धं नाटकमस्ति। तस्य नाटकस्य नाम किम्? गौरी, श्रीमन् अभिज्ञान शाकुन्तलम्। अस्तु, उत्तमं। श्रीपते, त्वं वद, वेदाः सन्ति, अत्र सम्बोधनपदं किमस्ति? श्रीपते, त्वं वद, वेदाः कति सन्ति? वेदाः चत्वारः सन्ति। चत्वारः सन्ति अथवा चत्वारि सन्ति वेदाः? चत्वारः। वेदाः, वेद हाँ, पुल्लिंगे, पुल्लिंग वेद इसलिए। पुल्लिंगे एकः, द्वौ, त्रयः, चारः। चत्वारि। नपुंसकलिंगे एकं, द्वे, त्रीणि, चत्वारि। स्त्रीलिंगे एक, द्वे, तिस्रः, चतस्रः। एवं रूपाणि सन्ति। पञ्च, षट्, सप्त, अष्ट, नव, दश, सर्वाणि रूपाणि पुल्लिंगे, स्त्रीलिंगे, नपुंसकलिंगे समानानि। लिंगे पञ्च बालकाः, स्त्रीलिंगे पञ्च बालिकाः, लिंगे पञ्च पुस्तकानि, पञ्चानि पुस्तकानि, पञ्चाः बालिकाः, पञ्चाः छात्राः न, पञ्च, षट्, सप्त इति स्मरन्तु। तर्हि वेदाः चत्वारः सन्ति। अत्र सम्बोधनपदमस्ति महोदय। महोदय। साधु, श्रीपते साधु। सत्यं हरितं, शंभो त्वं वद। श्रुतिः इति शब्दस्य कः अर्थः? श्रुतिः इति शब्दः अस्ति, कथं लिखितः इति पश्यन्तु। पुनः शब्दस्य कः अर्थः? शंभुः वदति, प्रथमं किं? विचिन्त्य स्वगतं। स्वगतम् इत्युक्ते
मन में। हाँ, मनसी, मन में ही जब हम कुछ बात सोचते, मैं पूछता हूँ और आप लोग, मैं कुछ पूछता हूँ और आप लोग उत्तर बोलने से पहले मन में सोचते होंगे ना, हे भगवान कठिनः एषः प्रश्नः। सामने नहीं बोलेंगे, लेकिन कब बोलेंगे? मन में। सामने क्या बोलेंगे? आचार्य जानामि। तो आचार्य अहम न जानामि, ये आप वाणी से बोल रहे हैं, तो ये है प्रत्यक्षम। और भगवान, हे भगवान कठिनः एषः, भगवान को याद करते हैं ना कभी कभी। प्रश्न गुरु जी पूछ रहे हैं और याद किस हैं? भगवान को, लेकिन मन में। तो मन में जो हम हैं उसको स्वगतम बोलते हैं। हे भगवान, कितना कठिन प्रश्न पूछ लिया। तो मन में जो बोलते हैं उसको स्वगत बोलते हैं, और स्वागतम तो जानन्ति भवन्तः। गुरुः तेजस्विनं पृच्छति, तेजस्विन् त्वं जानासि किम्? तेजस् वदति, नहि गुरो अहमपि न जानामि। कावेरी त्वम् उत्तरं जानासि, त्वं वदसि। कावेरी कावेरी शब्द से संबोधनम कावेरी। तेजस्वी शब्द तेजस्विन्। आचार्य अहम अपि न जानामि। गुरुमातरम् अभिलक्ष्य उद्दिश्य, अतः भवती एव अस्माकं साहाय्यं करोतु। साहाय्यं इत्युक्ते साहाय्यं कथं लिखितः इति पश्यन्तु। लेखन समये अत्र दोषः भवति बहुधा। साहाय्यं करोतु। साहाय्यं, साहाय्यम्। अस्तु तर्हि अहमेव वदामि। गुरुः न, गुरुमाता वदति। श्रुतिः इति शब्दस्य अर्थः वेदः इति भवति। श्रुति इति शब्दस्य अर्थः कः अस्ति? वेद। वेदानामेव अन्य नाम अस्ति श्रुतिः। प्रारम्भे वेदान् स्मृत्वा एव स्मरन्ति स्म, श्रुत्वा श्रुत्वा, अतः श्रुतिः इति नाम। नित्यत्वे अपि सा परम्परा अस्ति। माता उक्तवती, गुरुः वदति सुहृत् त्वं वद, वेदेषु कः वेदः लोकवेद इति नाम्ना प्रसिद्धः अस्ति? सुहृत् इत्यपि एकस्य छात्रस्य नाम अस्ति। सुहृत् इत्युक्ते मित्रं, किन्तु अत्र नाम अर्थे अस्ति। सुहृद् वदति न जानामि आचार्य। गुरुः वदति साधो तर्हि। साधुः इति कस्यचित् नाम अस्ति छात्रस्य। साधुः वदति अथर्ववेदस्य लोकवेद इति नाम प्रसिद्धम्। गुरुः वदति उत्तरं समीचीनम् अस्ति। सर्वान् उद्दिश्य साधु विद्यार्थिनः साधु। साधु इति पदः शाबाशी देने के लिए, उत्साहवर्धन के लिए प्रयोग होता है। बहु उत्तमम्, साधु, बहुत अच्छा, बहुत सुंदर, प्रोत्साहन के लिए शब्द प्रयोग होता है। साधु विद्यार्थिनः साधु, एतत् अव्यय रूपेण स्वीकर्तुं शक्नुमः वयम्, अथवा नपुंसकलिङ्ग एकवचने अत्र अस्ति। परम् इदानीं सायंकालः संजातः अस्ति। अत्र 10 प्रश्नाः सन्ति, 5-6 प्रश्न पूछे, पर इस तरह से पूरा कार्यक्रम है। तो वो कार्यक्रम करते करते संध्याकालः संजातः, सायं अभवत्। संजातः इत्युक्ते जातः, संजातः हो गया, अभवत्। अतः प्रश्नमञ्चकार्यक्रमम् अत्रैव समापयामः। संध्यावन्दनादिकर्मसु व्यापृताः भवेम। व्यापृताः इत्युक्ते संलग्नाः, उन कामों में हम लग जाते हैं। भारतीय परंपरायाः रक्षणम् अस्माकं परमं कर्तव्यम्। भारतीय परंपरायाः रक्षणम् अस्माकं परमं कर्तव्यम्। अतः एषः प्रश्नमञ्च इति कार्यक्रमः आवश्यकः। यथा आदिशति गुरुः इति उक्त्वा सर्वे विरमन्ति, कार्यक्रमं सम्पन्नं कुर्वन्ति। लोकवेद इति कः वेद प्रसिद्धः अस्ति, स्मरन्ति सर्वे? अथर्ववेद। वेद। अग्रे सुभाषितानि सन्ति, अधुना
बोधयामि अहं, किन्तु अत्र सम्बोधनपदानि कानि इति केवलं संक्षेपेण बोधयामि। भवन्तः स्वयं लोकवेद इति नाम्ना। अत्र सम्बोधनपदानि सन्ति सुभाषिते, तानि केवलं परीक्षे अनन्तरं सम्पन्नं करोमि। देवी सुरेश्वरी भगवती त्रिभुवनतारिणी तरलतरङ्गे। अत्र सुभाषितं तु सम्बोधनपदं किं किम् इति पदानि भवन्तः केवलं पठतु। एषा प्रथमा पङ्क्तिः अस्ति, देवी सुरेश्वरी भगवती गङ्गे त्रिभुवनतारिणी तरलतरङ्गे। सम्बोधनपदानि सन्ति वा? गंगे गंगे समीचीनम्। तरंगे तरलतरङ्गे सुन्दरम्। देवी सुरेश्वरी भगवती गंगे त्रिभुवनतारिणी तरलतरङ्गे। सर्वाणि सुभाषितपदानि। प्रथमपङ्क्त्याः सर्वाणि पदानि, एकं पदं न, सर्वाणि अपि पदानि सम्बोधनपदानि सन्ति। देवी सुरेश्वरी भगवती गंगे तारिणी तरलतरङ्गा तरलतरङ्गे। अग्रे अस्ति, शंकर मौलि विहारिणि विमले मम रास्तां तव पद कमले। अत्र एकं पदमस्ति, तस्य अहं विग्रहं केवलं करोमि। मम मतिरास्ताम्। अत्र भवन्तः कर्तुं शक्नुवन्ति वा विच्छेदं? मम मतिरास्ताम् विच्छेदं कर्तुं शक्नुवन्ति वा? मतिरास्ताम् आम्। किं भवति? किं भवति? मति धन आस्ताम्। मतिः आस्ताम्। अस्तु, तर्हि अत्र अस्यां पङ्क्तिमपि सम्बोधनपदमस्ति वा? विमले विहरिणी विमले शंकर मौलि विहारिणि विमले पदकमले। समीचीनम्। अत्र पदद्वयमस्ति सम्बोधनस्य। शंकर विहारिणी एकं, विमला विमले। पदकम शब्द से सप्तमी विभक्ति अस्ति। तव पद कमले, तुम्हारे पैरों में, तुम्हारे चरणों में, मम मति ही आस्ताम, मेरी मति ठहर जाए, विश्राम करे, मेरी मति वहां पर केंद्रित हो। अस्तु, भोगेश्वरी पुण्ये धन्ये देवी देवमयी मुनिवर वन्दे। संबोधन पदानि सन्ति वा? भुवनेश्वरी भुवनेश्वरी पुण्ये धन्ये धन्ये देवी देवमयी मुनिर्वत्ये न मुनिर्वत्ये सर्वाणि पदानि संबोधन पदानि। भो भुवनेश्वरी पुण्ये धन्ये देवी मयि मुनिवर वन्दे। अग्रे एकमपि पदबोधनस्य नास्ति। गंगास्तवम् इमम् अमलम्। केवलं विच्छेदं बोधयामि, भवन्तः अर्थचिन्तनं स्वयं कर्तुं शक्नुवन्ति। गंगा स्तवम् द्वितीया विभक्ति, जैसा लिखा जाए, स्तवम् इमम् और अर्थात निर्मलम, स्तवम अर्थात स्तुतिम तम। गंगा स्तवम इमम् अमलम नित्यं पठति नरः यः सः जयति सत्यम। एतत् सत्यम अस्ति, सः जयति। अस्तु, अग्रे द्वितीयं सुभाषितम् अस्ति। मातर्मेदिनी तात मारुतसखे तेजः सुबन्धो जलम् भ्रातर्निबद्ध एषः भवतामग्रे प्रणामाञ्जलिः। अत्र पदानि सन्ति वा?
मातरम मार्त मेदिनी सखे अतः मेदिनी आत मातः समीचीनम्। प्रथमं पदमस्ति मातः। अहम् सखे अङ्गुल्यां यतः किञ्चित् लेखने क्लेशः भवति, शुद्धता न भवति, अवगच्छन्तु। किन्तु मातः मेदिनी, मेदिनी इति कस्य नाम अस्ति जानन्ति वा भवन्तः? पृथ्वी। हे भूमि मातः, हे पृथ्वी मातः। मातः मातः पृथ्वी, पुनः तातः तात मारुतः, वायुरूपी पितः। सखे हे तेज रूपी सखे, हे जल जलम इति संबोधनमस्ति, तो जल भ्रातर और हे भ्रातः व्योम, व्योम इत्युक्ते आकाश। हे पृथ्वी मा, हे मारुत पितः, हे तेज सखे, हे जलम, हे जल सुबंधो भ्रातर। एतानि सर्वाणि अपि संबोधनपदानि। अहम एषः, मैं यह, अहम एषः भवताम अग्रे, आपके सामने प्रणामांजलि निबद्धः, प्रणाम की नमस्कार मुद्रा में निबद्ध हूँ, बंधा हुआ खड़ा हूँ। तो एतानि पदानि संबोधन पदानि सन्ति। अन्यत् वयं सर्वं पदम् अग्रिमवर्गे पश्यामः। सुभाषितस्य अर्थम् अत्र केवलम् एतस्य परिचय आवश्यकः। युष्मत् संग वशोपजाकृत उद्रेक स्फुरन् निर्मल ज्ञान अपार समस्त मोह महिमा। आपके संग, युष्मत संग वश, आपके संग के कारण, उपजातः हो गया है क्या, सुकृत उद्रेक, अच्छे, सु यानी अच्छे, सुकृत मतलब अच्छे कर्मों का उद्रेक हो गया है, और स्फुरत ज्ञान, और उससे क्या हुआ है, निर्मल ज्ञान स्फुरित हुआ, प्रकट हुआ है। और उस निर्मल ज्ञान के प्रकट होने से क्या हुआ है, अपास्त मोह महिमा, और समस्त मोह महिमा, अभी मोह है, अज्ञान का आवरण है, वो क्या हुआ है, अपास्त हो गया है। और इसके कारण से मैं क्या कर रहा हूं, लीन हो रहा हूं, उसमें व्याप्त होता जा रहा हूं। कहां पर, परे ब्रह्मणि, परम ब्रह्म में। एक व्यक्ति, एक भक्त ये प्रार्थना कर रहा है इन सब तत्वों से, प्रकृति के इन सब तत्वों से प्राप्त कर रहा है कि आपके साथ रहने के कारण से मेरे जो है पुण्य कर्म जागृत हो, और उससे मेरा ज्ञान जो है निर्मल हो गया है, दोष रहित हो गया है। और निर्मल ज्ञान के कारण मेरे जो अज्ञान की महिमा थी या मोह का जो आवरण था वो नष्ट हो गया है, और इसके कारण से मैं पर ब्रह्म में लीन हो रहा हूं। तो आपके कारण से मैं ये कर पा रहा हूं, आपके प्रति कृतज्ञता व्यक्त करता हूं, ऐसा ये भाव है इस सुभाषित का। इतना आपके लिए प्राप्त होगा। इसमें सुभाषितों में, दोनों ही सुभाषित में मुख्य प्रश्न आप है कि आप इन संबोधन पदों को पहचान सके। ना ही रख के वर्गम अत्रैव संपन्नम कुर्मः। प्रश्नः कोऽपि अस्ति वा, कोऽपि विषयः अस्पष्टि भवतां तर्हि प्रष्टुं शक्नुवन्ति। महोदय, हाँ, मतिरास्ताम्, अत्र किमर्थम् आस्तां द्विवचने, मतिः आसीत् इति किमर्थं नास्ति? आसीत् इति क्रियापदं नास्ति, आस्ते, आसाते, आसते, आस धातु है, आस्ते अर्थात उपविशति। तो ये आत्मनेपद की धातु भी हमने पढ़ी नहीं है, तो इसलिए मैं नहीं आपको आस्था। और आस्ते एतस्य लोट लकारे भवति, आस्ताम, आसाताम, आस्ताम, मम मतिः आस्ताम, भवान अत्र आस, भवान अत्र उपविशतु, भवन्तौ अत्र आसाताम, आप दोनों अत्र उपविशताम, आस्ताम उपविशताम, आस्ताम उपविशतु, भवन्तः, भवान भवती, भवान भवन्तः, भवन्तः
अत्र आसताम्, भवन्तः सर्वे उपविशन्तु। लोट् लकार अस्ति किन्तु आत्मनेपदस्य अस्ति आस्ताम्। एतस्य विषये वयम् अग्रे पठामः। सर ये साधु साधु संबोधन आया, फिर भी इसने साधु ही लिखा है, साधु नहीं होगा? वो दो बार साधु साधु अलग है, वो संबोधन का नहीं है। वो साधु शाबाश के लिए है, और जहाँ नाम आया है वहां साधु संबोधन कर दिया। ये साधु संबोधन का नहीं है, अव्यय शब्द है। तो अव्यय के बाद भी वो चिन्ह संबोधन का लगता है। शाबाश बोले हैं, इसके लिए वहां पर वो चिन्ह लगाया है, विस्मय चिन्ह, वहां भी लगेगा। सही कहा, ठीक है। अन्य कोऽपि प्रश्न अस्ति वा भवत्सु कस्यापि? सर कल वाला जो था ना वो कौन पूछ रहे हैं? सर एक शंका थी कल वाले सर्वशया स्वासिनिका इत्युक्ते सर्वशया स्वासिनिका सर्व आशय आश्वासिनी। आशय मतलब आश्वासिनी मतलब आश्वस्त करने वाली, सभी इच्छाओं को आश्वस्त करने वाली या पूर्ण करने वाली। तो इच्छाएं मन करते हैं, तो सभी मनुष्यों को संतुष्ट करने वाली, तृप्त करने वाली, आश्वस्त वाली, सभी व्यक्तियों को हमारी दृष्टि जो है, जो भी हमें देख, उनको आश्वस्त कर, संतुष्ट, तृप्त, दृष्टि में आश्वस्ति भाव हो, संतुष्टि भाव हो। धन्यवाद। अन्य कस्यापि प्रश्नः अस्ति? तर्हि शान्तिमन्त्रेण वर्गं सम्पन्नं कुर्मः। कः शान्तिमन्त्रमद्य? कः वदति शान्तिमन्त्रम्? प्राप्तिः भवति, वदतु। किन्तु नेट्वर्क् समस्या अस्ति। अस्तु, रेखा महोदय, अक्षय महोदय, सीता महोदय, स्वागतम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। नमो नमः। धन्यवादः सर। धन्यवाद। नमो स्वागतम्। धन्यवाद आचार्य। नमो नमः। शुभदिनं। नमो नमः आचार्य, शुभदिनं। नमो नमः, शुभदिनं।